हाँ भी होते हैं। अच्छा रात्रि रूपान से यहाँ जूम आउट है बहुत। पुनः अत्र इधर जूम इन करूंगी तदा कीबोर्ड गच्छति स्म। पुनः हाँ तद कीबोर्ड आने लगे तद जूम आउट होती। अस्तु अस्तु अस्तु। अहं विचारं चिन्तयामि। मम विचारः कश्चन अस्ति अत्र, यदि तद् इमेज् निष्कासयामः, इमेज् अस्ति खलु, तत् पूर्णतः निष्कासयामः, अत्रैव भवती सम्पादनं कर्तुं शक्नोति। अत्र स्पेस् समस्या नास्ति, यत्र कर्सर् अस्ति तत्रैव तद् उट्टङ्कितम् आगच्छति, डिलीट् भवति खलु। अत्र पूर्वं सत्यम्। समस्या नास्ति यथा डिलिङ्गर् मध्ये खलु, अतः तदेव अत्र कल्पयामश्चेत् सम्यक् स्यात् खलु। नाम अत्र भवती उट्टङ्कयिष्यति, अत्रैव सेव् कर्तुं शक्नोति। केवलं तत्र इमेज् द्रष्टुं भवती यथा साधारणं यथा पूर्वं करोति स्म तथा एवम्। आम् गवाक्षान्तरं गत्वा पश्यति, तथा करोति चेत् सम्यक् भवति वा? तद् चेत् इत्युक्ते अत्र सेव् भवति इत्यतः वदनस्य आमाम् वा सेव् कर्तुं सरलं, भवान् पुल् रिक्वेस्ट् इत्यादिकं प्रेषणस्य अपेक्षा न भवति। ड्रैव् मध्ये अपि कर्तुं शक्नोमि खलु, तथैव डाक्स् मध्ये अपि, गूगल् डाक्स् इत्यत्रापि। तत्र किं भवति, तत्र पुनः पुनः कापि पेस्ट् करणीयं भवति, अपि च मया कापि पेस्ट् करणीयं स्यात् खलु। अस्तु। यतः गूगल् डाक्स् इत्यत्र अहं प्रिण्ट् लेऔट् इति यच्छामि चेत् तद् मह्यं यथा प्रिण्ट्